वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गे 24तमं सत्रम् एतदस्ति। शुद्धिकौमुदी पुस्तके 55-100तमं पृष्ठं वयं परिशीलयन्तः आस्म। तत्र इदानीं प्रथमं वाक्यम् अस्ति। परिशीलनयोग्यं प्रथमं वाक्यम् अस्ति। सः ग्रन्थः पठितः। सः ग्रन्थः पठितः। पठितः इति अस्थाने सः नाम कश्चन जनः अस्ति, गोविन्दः वा मुकुन्दः वा कश्चित्। सः ग्रन्थं पठितः इति वाक्यमस्ति। अत्र पठितः इति अस्थाने पठितवान् इति प्रयोक्तव्यम्। सः ग्रन्थं पठितवान्। किमर्थम् इति चेत् अत्र कर्तृर्थे प्रत्ययः इष्यते। कर्तृर्थे यः प्रत्ययः विहितः अस्ति सः अत्र अपेक्षितः अस्ति। सकर्मकधातुभ्यः कर्मणि एव क्तप्रत्ययः न तु कर्तरि। तत्र आवरणे अन्यत् किञ्चिदस्ति। गत्यर्थकात् अकर्मकात् च अन्येभ्यः इत्युक्ते गत्यर्थकेभ्यः कर्तरि अपि क्तप्रत्ययः भवति, अकर्मकेभ्यः कर्तरि अपि क्तप्रत्ययः भवति। तान् विहाय सर्वत्रापि कर्मणि एव क्तप्रत्ययः न तु कर्तरि। अतः पठितः इति कर्मणि क्तः। पूर्वदर्शितं वाक्यं कर्तरि अस्ति। कर्तरि क्तवतु प्रत्ययः। क्तप्रत्ययः कर्मणि भावे पुनः गत्यर्थकेभ्यः कर्तरि अपि भवितुम् अर्हति। अतः पठितवान् इत्येव प्रयोक्तव्यम्। तर्हि पठितः इति न भवति वा इति पृच्छामश्चेत् पठितः इति भवति, किन्तु कर्तृर्थे न भवति, कर्मार्थे भवति। तेन ग्रन्थः पठितः। मया वेदः पठितः। पठितः इति भवितुमर्हति, कर्मार्थे भवितुमर्हति, कर्तरि पठितः इति न भवति इति तात्पर्यम्। इदानीं तर्हि आहत्य क्तप्रत्ययसङ्ग्रहः, क्तप्रत्ययः कुत्र भवति, कथं भवति इत्यादिकम् इदानीं किञ्चित् विस्तरेण प्रदर्श्यते। क्तप्रत्ययसङ्ग्रहः इत्थं। कथम् इति चेत् सर्वे सकर्मकाः धातवः कर्मणि क्तप्रत्ययं प्राप्नुवन्ति। यथा तेन ग्रन्थः पठितः, मया चित्रं दृष्टं, तया भगवद्गीता पठिता। अत्र सर्वत्रापि क्तप्रत्ययः अस्ति, कर्मणि क्तप्रत्ययः। अकर्मकाः सर्वे भावार्थे क्तप्रत्ययं प्राप्नुवन्ति। अकर्मकाः धातवः सन्ति चेत् तेषां प्रयोगः द्विधा। कर्तरि प्रयोगः, भावे प्रयोगः इति। भावार्थे क्तप्रत्ययं प्राप्नुवन्ति। यथा पुष्पेण विकसितं, मया उत्थितं, भवता अथवा भवद्भिः उपविष्टम्। अत्र सर्वत्र अकर्मकाः धातवः प्रयुक्ताः सन्ति।
तेषां सर्वेषां भावे क्तप्रत्ययः। भावे एकवचनस्यैव प्रयोगः क्रियते, नपुंसकलिङ्गत्वेन प्रयोगः क्रियते। अतः पुष्पेण विकसितं, मया उपविष्टं, भवता उत्थितम् एवं प्रयोगाः भवन्ति। अकर्मकाः सर्वे कर्तृर्थे अपि क्तप्रत्ययं प्राप्नुवन्ति। पुष्पं विकसितं, मया उत्थितं, भवत्या उपविष्टम् इत्यादीनि वाक्यानि मया यानि उक्तानि, तत्र सर्वत्र क्तप्रत्ययः अस्ति, किन्तु सः क्तप्रत्ययः भावे अस्ति। अतः मया, भवता, भवत्या इति कर्तुः तृतीया विभक्तिः उक्ता अस्ति। कर्तरि अपि अकर्मकधातुभ्यः क्तप्रत्ययः भवति। कथम् इति चेत् उत्थितः, सः उत्थितः, गोविन्दः उत्थितः। अत्र ष्ठा धातुः अस्ति, सः धातुः अकर्मकः अस्ति, तस्य कर्तरि क्तप्रत्ययः गोविन्दः उत्थितः। उपविशति इति वदामः, बालिका उपविशति, तस्य कर्तरि अपि क्तप्रत्ययः भवति, बालिका उपविष्टा, महिला उत्थिता, कर्तरि क्तप्रत्ययः। अतः एव कर्तृवाचकस्य प्रथमा विभक्तिः अस्ति, कर्तरि क्तप्रत्ययः। उत्थितवान् इति दर्शितमस्ति अत्र, किन्तु उत्थितवान् इत्यत्र तु क्तवत् प्रत्ययः। उत्थितः इत्यत्र क्तप्रत्ययः, उत्थितवान् इत्यत्र क्तवत् प्रत्ययः। उभयत्रापि कर्तृर्थे एव प्रत्ययः, कर्तरि प्रयोगः एषः। एवं कर्मार्थे भावार्थे अकर्मकेभ्यः कर्तरि च क्तप्रत्ययः स्यात्। सकर्मकेषु कर्तरि गत्यर्थकाः श्लिषादयः केचन च क्तप्रत्ययं प्राप्नुवन्ति, न अन्ये। साधारणः नियमः कः इति चेत् सर्वेभ्यः सकर्मकधातुभ्यः कर्मणि एव क्तप्रत्ययः, कर्तरि नास्ति, सामान्य नियमः। किन्तु अपवादः अस्ति, तत्रापि ये गत्यर्थकाः धातवः सन्ति, यस्य धातोः गतिः गमनम् इति अर्थः अस्ति। उदाहरणार्थं गच्छति गमनम् इत्यर्थः, याति, याति इत्युक्तं चेदपि गच्छति इत्येव अर्थः, प्राप्नोति तस्यापि गमनम् इत्येव अर्थः, व्रजति गमनम् इत्यर्थः। अतः ये धातवः गत्यर्थकाः सन्ति तेभ्यः धातुभ्यः तथैव श्लिषादिभ्यः, श्लिष इति एकः धातुः, तदारभ्य अन्ये केचन धातवः सन्ति, तश्लिषादिभ्यः च कर्तरि अपि क्तप्रत्ययः भवति। सूत्रमस्ति गत्यर्थ अकर्मक श्लिष शीङ् स्थास वस जन रुघ जीर्यतिभ्यश्च इति सूत्रमस्ति। एतेन सूत्रेण गत्यर्थकाः ये धातवः सन्ति तेभ्यः धातुभ्यः, तथैव श्लिषादिभ्यः केचन धातवः सन्ति ये तेभ्यः च कर्तरि अपि क्तप्रत्ययः भवति। अन्यथा अन्येषां सर्वेषां सकर्मकधातूनां कर्मणि एव क्तप्रत्ययः। उदाहरणद्वारा इदानीं ग्रन्थकारः विशदयति। फलितः अर्थः, फलितः अर्थः कः, फलितोऽर्थः कः इति इदानीं सः दर्शयति। पृष्ठसङ्ख्या
षट्पञ्चाशदधिकं पृष्ठम्। अत्र अस्ति पश्यन्तु। क्तप्रत्ययः भूते क्तप्रत्ययः, भूतकालार्थे एव क्तप्रत्ययः। सः सर्वेभ्यः सकर्मकेभ्यः कर्मणि, कर्मणि सर्वेभ्यः सकर्मकेभ्यः, तथैव सर्वेभ्यः अकर्मकेभ्यः भावे क्तप्रत्ययः। अनन्तरं कर्तरि केभ्यः भवति इति चेत् गत्यर्थकेभ्यः श्लिशादिभ्यः अपि कर्तरि अपि भवति, तथैव सर्वेभ्यः अकर्मकेभ्यः कर्तरि अपि क्तप्रत्ययः भवति। एतद् चित्रं चित्ररूपेण यत् दर्शितमस्ति एतत् सम्यक् स्मरामः चेत् अस्माकं क्लेशः न भवति। तथापि यदि क्लेशः भवत्येव इति चिन्तयामः चेत् वयं सर्वत्रापि कर्मणि प्रयोगे एव वदामः। मया गतं, मया पठितं, मया लिखितं, मया अटितं, मया उपविष्टं, कर्मणि वा भावे वा तस्यैव प्रयोगं कुर्मः चेत् दोषस्य संभावना न्यूना भवति। कर्तरि कदा? मया न, अहं गतः, अहं यातः इत्यर्थकः भवेत् खलु, तथा प्रयोक्तव्यं। तादृश अवसरेषु वयं यदि तवतु प्रत्ययान्तं रूपमेव यदि वदामः, अहं गतवान्, अहं प्राप्तवान्, अहं यातवान्, तदा अस्माकं दोषः न्यूनः भवति। एषः मार्गः आश्रयितुं शक्यते। अग्रिमं वाक्यं परिशीलयामः। अरण्ये व्याघ्राः हरिणान् निश्शङ्कं निहन्ति। व्याघ्राः हरिणान् निहन्ति, हन्ति इत्येव नि इति उपसर्गः, निहन्ति। वाक्ये दोषः अस्ति। निघ्नन्ति इति प्रयोक्तव्यम्। किमर्थम् इति चेत् हन्ति इत्यस्ति, किन्तु हन्ति इति एकवचनम्, निहन्ति इति तु एकवचनान्तम्, अपेक्षा तु बहुवचनान्तस्य। किमर्थं? कर्तृपदमस्ति व्याघ्राः इति बहुवचनान्तं, तः क्रियापदमपि बहुवचनान्तम् अपेक्षितम्। अपेक्षा तो बहुवचनान्तस्य। पठन्ति, वदन्ति इत्यादौ बहुवचनान्ते अन्तेः दर्शनात् निहन्ति इत्यत्रापि बहुवचनान्तस्य भ्रमः। किमर्थम् अस्माकं भ्रमः भवति इति चेत् गच्छन्ति, पठन्ति, लिखन्ति अस्ति, तद्वदेव निहन्ति इत्यत्रापि अन्ति इति श्रूयते, अतः तदेव बहुवचनम् इति भ्रमः भवितुम् अर्हति। तो हन्ति इत्यत्र यः नकारः श्रूयते सः धातोः न तु झि प्रत्यय संबन्धिनः। इदानीं सर्वत्रापि गच्छन्ति, पठन्ति, लिखन्ति इत्यादिषु किमर्थं नकारः श्रूयते इति चेत् तत्र झि प्रत्ययः, तिप् तस् झि इति प्रथमपुरुषे बहुवचने झि इति प्रत्ययः, तस्य झोन्तः इति पुनः अन्तादेशः भवति, नकारः श्रूयते, गच्छन्ति, पठन्ति इत्यादि तत्र अस्ति। किन्तु अत्र तु धातुः एव हनहिंसागत्योः, तत्रैव हन् इति नकारः अस्ति। यः नकारः श्रूयते सः धातोः एव, न तु झि प्रत्यय संबन्धिनः। अतः एकवचने हन्ति इत्येव भवति, बहुवचने तो हन्ति, हतः, घ्नन्ति इति रूपं भवति। अतः नि उपसर्गः निघ्नन्ति इति रूपं सिद्धम् अभवत्। अतः शुद्धं वाक्यम् अरण्ये व्याघ्राः हरिणान् निश्शङ्कं निघ्नन्ति इति। अग्रिमं वाक्यमस्ति
इदानीं किं करणीयम् इति योचयन् आसीत् गणेशः। योचयन् इति असाधु, आलोचयन् इति आलोचमानः इति चिन्तयन् इति वा प्रयोक्तव्यम्। बहु चिन्तनं करोति चेत् सः योचनां करोति। मातृभाषायां तथा प्रयोगः अस्ति, अस्मदीय कन्नडभाषायां तु तथैव अस्ति। योचना इति शब्दः अस्ति, योचनां करोति इति वदन्ति। किन्तु संस्कृते योचयति इति क्रियापदं संस्कृते नास्ति, योचयति इति नास्ति। तस्मिन् अर्थे तर्हि किमस्ति इति चेत् आलोचयति इति वा आलोचते इति वा अस्ति। तत्र आलोचते तस्यैव स्वार्थेव निच् कुर्मः चेत् आलोचयति इत्यपि रूपं भवति। अतः आलोचते इत्यस्ति चेत् आलोचयति इत्यस्य शत्रुप्रत्यये सति आलोचयन् इति रूपं भवति। शानच् प्रत्ययं कुर्मः चेत् आलोचमानः इति भवति। शत्रुप्रत्ययः वा शानच् प्रत्ययः वा। शत्रुप्रत्ययः चेत् आलोचयन् आलोचयति इत्यस्य आलोचते इत्यस्य निच् प्रत्ययं कृत्वा आलोचयति यथा कुर्मः तस्य शत्रुप्रत्ययः भवति चेत् आलोचयन् अस्ति गणेशः इति रूपं भवति। निच कृत्वा आलोचते इत्येव वदामश्चेत् आत्मनेपदित्वात् तस्य शानच् प्रत्ययः, तदा आलोचमानः इति भवति। गणेशः आलोचमानः अस्ति इत्यपि रूपं भवितुमर्हति। योचयति इति क्रियापदं संस्कृते नास्ति, येन योचयन् इति रूपं सिद्ध्येत्। योचयन् इति रूपं तु न सिद्ध्यति। अतः आलोचयन् इति वा आलोचमानः इति वा वक्तव्यम्। अग्रिमं वाक्यं, भवन्तः पुनः अपि मम गृहम् आगमिष्यन्तु। सम्भाषणशिबिरादिषु अस्माकं एषः अनुभवः भवति। वयं शिबिरार्थिनः उद्दिश्य भविष्यत्कालरूपाणि पाठयामः। क्रियापदानां गच्छति गमिष्यति, पठति पठिष्यति, लिखति लेखिष्यति रूपाणि वाचयामः। लोट् लकारं यदा पाठयामः वयं तो गच्छतो पठतो लिखतो इत्येव पाठयामः, किन्तु छात्राः शिक्षार्थिनः किं चिन्तयन्ति? आगच्छतु इति वदामः चेत् वर्तमानकालः, तर्हि भविष्यत्काले यदा वक्तव्यं भवति, यथा गच्छति इत्यस्य गमिष्यति इत्यस्ति, गच्छतु इत्यस्य गमिष्यतु इति स्यात्, आगच्छतु इत्यस्य आगमिष्यतु इति स्यात् इति भ्रान्त्या प्रयोगं कुर्वन्ति। आगमिष्यन्तु इति अपशब्दः, आगच्छन्तु इत्येव भाव्यम्। लोटः कालवाचकत्वं नास्ति। केचन धातवः कालं सूचयन्ति, कालवाचकाः केचन लकाराः, धातवः न, केचन लकाराः कालवाचिनः, अन्ये केचन लकाराः कालं न सूचयन्ति। विधिः, निमन्त्रणम्, आमन्त्रणम्, आज्ञा इत्यादि अर्थान् सूचयन्ति, प्रार्थना इत्यादि अर्थान् सूचयन्ति। भविष्यतः प्रतीतिः तु क्वचित् भवितुम् अर्हति, यद्यपि लकाररूपं प्रयुक्तमस्ति,
भविष्यत्कालस्य प्रतीतिः भवति, कुत्रचित् भवितुमर्हति। सर्वेभ्यः धातुभ्यः लृटि नाम भविष्यत्काले स्यकारस्य श्रवणात् प्रार्थनादौ लोटितु इत्यस्य श्रवणात् च भ्रान्त्या एतदुपयमपि योजयित्वा आगमिष्यन्तु दास्यन्तु इत्यादीन् प्रयोगान् कुर्वन्ति केचन। यथा मया आदौ उक्तमस्ति, गमिष्यति पठिष्यति इत्यादीनि रूपाणि जानन्ति। लृट् लकारः लकारः इति पाठितं न भवति, किन्तु श्वः परश्वः आगामि वर्षे इति वक्तव्यं भवति। तदा यदि प्रार्थनादिकं कुर्मः, भवन्तः आगामि वर्षे आगमिष्यन्तु इति वदामः। आगच्छतु इति वदामश्चेत् वर्तमानकाले इति भानं भवति तस्य। भविष्यत्काले इति स्पष्टं कर्तुम् इच्छति सः। तदर्थं किं करोति? आगामि मासे भवन्तः आगमिष्यन्तु इति वदति। किन्तु एवं न वक्तव्यम्। भविष्यत्कालः भवतु, आगामि जन्म वा भवतु, भवन्तः सर्वे मम गृहम् आगामि जन्मनि आगच्छन्तु इत्येव, आगमिष्यन्तु इति न वक्तव्यम्। अग्रिमं पृष्ठं 57,100तमं पृष्ठम्। परश्वः प्रातः एव अहम् आगच्छामि। परश्वः प्रातः एव, परश्वः प्रातः एव अहम् आगच्छामि। परश्वः आगच्छामि इति प्रयोगः दुष्टः। परश्वः आगमिष्यामि इति प्रयोक्तव्यम्। आगच्छामि इति वर्तमानकालः लट् लकारः, आगमिष्यामि इति भविष्यत्कालः लृट् लकारः। परश्वः इत्यस्ति, अतः लृट् लकारस्य प्रयोगः करणीयः। प्रादेशिकभाषायाः प्रभावतः प्रायः दाक्षिणात्याः लृटि प्रयोक्तव्ये लटं प्रयुञ्जते। संस्कृते तु वर्तमाने लट् भविष्यति लृट् इति विवेकः। प्रायः औत्तराः सम्यक् वदन्ति एतद्विषये, लृट् लकारस्य प्रयोगं कुर्वन्ति। अस्माकं मुखात् अधिकतया लट् लकारस्य प्रयोगः एव निस्सरति। मातृभाषायाः प्रभावः तत्र कारणम्। अहं परश्वः आगच्छामि इति वयं वदामः, तथा न वक्तव्यम्। सामान्य संभाषणे के दोषाः भवन्ति इति तादृशदोषाणां संग्रहः कृतः अस्माभिः। तथा संगृहीतानामेव दोषाणां परिष्कारार्थम् इदं पुस्तकं प्रवृत्तमस्ति। अतः एतादृशानि वाक्यानि कार्यकर्तॄणां मुखात् आगतानि, तानि एव संगृह्य अत्र परिष्कारः कृतः अस्ति। अग्रिममपि तादृशमेव वाक्यं, बहूनां मुखात् निस्सरत् वाक्यमस्ति अग्रिमम्। यदि भवान् वदति स्म तर्हि अहं करोमि स्म। किमपि कार्यम् अन्यः न कृतवान्, किमर्थं न कृतवान् इति एषः प्रश्नं कृतवान्। तदा सः उत्तरं वदति, भवान् न उक्तवान्, अहं न कृतवान्। यदि भवान् वदति स्म तर्हि अहं करोमि स्म इति वाक्यम्। एषा वाक्यरचना दोषयुक्ता। यदि भवान् अवदिष्यत् तर्हि अहम् अकरिष्यम्। शुद्धं वाक्यमस्ति, यदि भवान् अवदिष्यत् तर्हि अहम् अकरिष्यम् इति वक्तव्यम्। अथवा अन्यः अपि मार्गः अस्ति। यदि भवान् वदेत् तर्हि अहं कुर्याम्। विधिलिङ्लकारस्य प्रयोगः पूर्वं कृतः अस्ति, लृङ्लकारस्य प्रयोगः कृतः अस्ति। यदि भवान् अवदिष्यत्
अथवा वदेत् तर्हि अहम् अकरिष्यम् अथवा कुर्याम् इति प्रयोक्तव्यम्। अत्र लटासः स्म प्रयोगः कृतः अस्ति। यदि भवान् वदति स्म तर्हि अहं करोमि स्म। लटासः स्म इत्यस्य प्रयोगः कृतः अस्ति। अतः वस्तुतः स्म इत्यस्य प्रयोगः कदा क्रियते? भूतकालार्थे एव। अतः इदानीं तथा प्रयोगः कृतः अस्ति। वाक्यस्य अर्थः कः जातः इति चेत् यदि भवान् अवदत् तर्हि अहम् अकरवम् इत्यर्थः अवबुध्यते। यदि भवान् वदति स्म तर्हि अहं करोमि स्म इति वाक्यस्य अर्थः। यदि भवान् अवदत् तर्हि अहम् अकरवम् इत्यर्थः भवति। किन्तु तादृशः अर्थः अत्र न अन्वितः, अपेक्षितः अपि नास्ति सः अर्थः, न वा अभिप्रेतः। क्रियायाः अनिष्पत्तिः कार्यकारणभावः च अभिप्रेतः वक्त्रा। क्रिया न जाता इत्युक्ते भवान् न उक्तवान् एव, सा क्रिया नाभवत्। अहमपि कार्यं न कृतवान्, क्रिया न जाता, क्रियायाः अनिष्पत्तिः। तथैव तयोः कार्यकारणभावः अस्ति। भवान् वदति अहं करोमि, मम कार्यकरणे भवतः कथनं यदस्ति तद् कारणं भवति। अतः क्रियायाः अनिष्पत्तिः कार्यकारणभावः एतदपेक्षितं। तदस्ति चेत् एतद् भावम् अभिव्यञ्जयितुं, तादृशम् अर्थम् अभिव्यञ्जयितुं लृङ्लकारः प्रयोक्तव्यः। लृङ्लकारः तस्मिन्नेव अर्थे विहितः अस्ति। यत्र क्रिया निष्पन्ना नास्ति, कार्यकारणभावश्च अस्ति, तत्र लृङ्लकारस्य प्रयोगः इत्यस्ति। अतः यदि भवान् अवदिष्यत् तर्हि अहम् अकरिष्यम् इति वाक्यं प्रयोक्तव्यम्। कदाचित् वयं लृङ्लकारस्य रूपाणि न जानीमः इति चिन्तयामश्चेत् अन्यः अपि मार्गः अस्ति। अतः न एतस्मिन्नेव अर्थे लिङ् अपि प्रयोक्तुं शक्यः। लिङ्लकारः, विधिलिङ्लकारः अपि प्रयोक्तुं शक्यः। तस्मात् यदि भवान् वदेत् तर्हि अहं कुर्याम्, वदेत् कुर्याम् इत्येतद् वाक्यमपि विवक्षितस्य अर्थस्य द्योतने समर्थः एव। लटासः स्म प्रयोगः तु एतस्मिन् अर्थे परिहरणीयः एव। यदि भवान् पूर्वमेव सूचयिष्यति स्म तर्हि अहम् एतद् कार्यं करोमि स्म इति न वक्तव्यम्। यदि भवान् असूचयिष्यत् तर्हि अहम् अकरिष्यम् इति वक्तव्यम्। अथवा यदि भवान् सूचयेत् तर्हि अहं कुर्याम्, लिङ्लकारस्य प्रयोगः अपि शक्यते। वस्तुतः अत्र उक्तं नास्ति, अन्यः अपि तृतीयः प्रकारः अपि अस्ति वाक्यप्रयोगस्य। तत् कथम् इति चेत् क्तवतु रूपेण सह प्रयोगः। कथम् इति चेत् यदि भवान् उक्तवान् स्यात् तर्हि अहं कृतवान् स्याम्। यदि भवान् सूचितवान् स्यात् तर्हि अहं कृतवान् स्याम्। एतस्य प्रयोगं कृत्वापि क्तवतु अनन्तरम् असुधातोः विधिलिङ्ग् रूपाणि एतैः सह अपि निर्वहणं कर्तुं शक्यते। त्रिधा व्यवस्था अस्ति। स्म इत्यस्य प्रयोगः अस्मिन् अर्थे न करणीयः। अग्रिमं वाक्यमस्ति। कश्चन मार्गेण गच्छन् आसीत्, तदा पुरतः व्याघ्रः आगतः। व्याघ्रं दृष्ट्वा
सः कंपितुम् आरब्धवान्। कंपितुम् आरब्धवान् इति प्रयोगः दोषाय। व्याघ्रं दृष्ट्वा सः कंपितः जातः इति प्रयोगः उचितः। व्याघ्रदर्शनात् तस्मिन् कंपनक्रिया स्वयम् उत्पन्ना। तां क्रियां सः यत्नेन न आरभते। व्याघ्रस्य दर्शनं जातं, तदनन्तरं सः अहम् एतस्य कार्यस्य आरम्भं करोमि इति चिन्तयित्वा कंपनस्य आरम्भं सः न कृतवान्। स्वयमेव कंपनम् आरब्धम् अस्ति। तां क्रियां सः यत्नेन न आरभते, अतः कंपितः जातः इति प्रयोगः उचितः। व्याघ्रं दृष्टवती तस्मिन् कंपनम् उत्पन्नम्। सत्सप्तमी प्रयोगेण सह व्याघ्रं तस्मिन् दृष्टवती सति कंपनम् आरब्धम् इति भङ्ग्यन्तरेण अपि एषः अभिप्रायः आविष्कर्तुं शक्यः। अग्रिमं वाक्यमस्ति। सः किमपि वक्तुं प्रस्थितः। वक्तुं प्रस्थितः। कश्चन भाषणस्य आरम्भं करोति, मध्ये कश्चन प्रश्नं पृच्छति, तस्य उत्तरम् उक्त्वा अहं किं वक्तुं प्रस्थितः आसम्, स्मृत्वा अनन्तरं वदति अहं किं वक्तुं प्रस्थितः आसम्। तादृशाः प्रयोगाः श्रूयन्ते। वक्तुं प्रस्थितः इति न प्रशस्तः प्रयोगः। वक्तुं प्रस्थितः, वक्तुम् उद्युक्तः इति प्रयोक्तव्यम्। अहं किं वक्तुम् उद्युक्तः, एवं प्रयोगः करणीयः। अत्र प्रस्थानस्य न कोऽपि अवसरः। अहम् आपणं गन्तुं प्रस्थितः इति वदामः, तदा निश्चयेन स्यूतं गृहीत्वा धनम् अस्ति वा नास्ति वा इति दृष्ट्वा अनन्तरं प्रस्थानं कुर्मः। प्रस्थानमस्ति तत्र। अत्र तु प्रस्थानस्य न कोऽपि अवसरः। वक्ता उद्यमं करोति, यत्नं करोति, उद्यमं करोति, अतः वक्तुम् उद्युक्तः इति प्रयोक्तव्यम्। लोकभाषायाः प्रभावतः वक्तुं प्रस्थितः इत्यादयः प्रयोगाः क्रियन्ते अस्माभिः। एतादृशाः प्रयोगाः यत्नतः परिहरणीयाः। अग्रिमं पृष्ठं प्रथमं वाक्यं। रामः रावणम् असंहरत्। पुनः वदामि, अत्यन्तं प्रौढान् मनसि निधाय लिखितं पुस्तकं न एतत्। साधारणाः भाषाभ्यासिनः अस्मादृशाः। अतः अत्र सामान्यतः अस्मादृशानां भाषायां ये दोषाः भवन्ति तानेव संगृह्य एषः ग्रन्थः लिखितः अस्ति। रामः रावणम् असंहरत्। असंहरत् इति अपशब्दः। तर्हि किं वक्तव्यं? समाहरत्। समाहरत् इति प्रयोक्तव्यम्। संहरति इत्यत्र सम् इति उपसर्गः, हरति इति लडन्तं रूपं, लङन्तं रूपं। हरति इत्यस्य अहरत् इति भवति, सम् अनन्तरम् अहरत्, समहरत् इति रूपम्। भूतकाले लङि अडागमः भवति धातोः। लङ्लकारे भूतकाले सर्वेषां क्रियापदानां प्रथमः वर्णः अ इति भवति। अपठत्, अपठथान्, अपठताम्, अपठन्, अगच्छत्, अगच्छताम्, अगच्छन्, अगच्छः इत्युक्ते सर्वत्रापि पूर्वम् अकारः अस्ति।
कथम् आगतः सः अकारः इति चेत् अट् आगच्छति, अडागमः भवति। भूतकाले लङि अडागमः भवति धातोः। स च अडागमः धातोः पूर्वं भवति, न तु उपसर्गात् पूर्वम्। धातोः पूर्वं यदि कश्चन उपसर्गः अस्ति चेत् इदानीं संहरति, अडागमः हरति इति धातोः पूर्वम् आगच्छति, न तु सम् इत्यस्मात् पूर्वं, न तु उपसर्गात् पूर्वम्। अतः सम् आहरत् समहरत् इति रूपम्। वाक्यप्रयोक्त्रा तु अडागमः उपसर्गात् पूर्वं कृतः अस्ति, स च दोषाय। अतः सः असंहरत् इति प्रयोगं कृतवान् अस्ति। परिहरति इत्यस्ति, तत्रापि परि इति उपसर्गः, हरति इति क्रियापदं लट् लकारे। किं करोति सः इदानीं लङ्लकार प्रयोगं करोति। हरति इत्यस्य अहरत् इति, अपरिहरत् इति कश्चन वक्तुम् अर्हति। न परि उपसर्गः अनन्तरम् अहरत् पर्यहरत् इति रूपं भवति। अपरिहरत् न पर्यहरत्। किमर्थम् इति चेत् अडागमः धातोः पूर्वमेव, उपसर्गात् पूर्वं न इति। अग्रिमं वाक्यमस्ति, एवम् उक्त्वा देवः अन्तर्धानः जातः। भक्तमुद्दिश्य देवः किञ्चित् उक्तवान्। एवम् उक्त्वा देवः अन्तर्धानः जातः, अन्तर्हितः जातः इति वक्तव्यम्, अथवा अन्तर्धानं गतः इति वा प्रयोक्तव्यम्। प्रकारद्वयम्, अन्तर्हितः जातः अथवा अन्तर्धानं गतः इति वा प्रयोक्तव्यम्। अन्तर्धानः जातः इति तु अयुक्तम्, अनुचितम्। किमर्थम् इति चेत् अत्र धान्य इति धातुः, धान्य धातोः ल्युट् प्रत्यये सति धानम् इति रूपम्। क्तप् प्रत्यये तु हितम् इति रूपम्। ल्युट् प्रत्यये सति धानम् इत्येव रूपं, समीचीनं। किन्तु क्तप् प्रत्ययः क्रियते चेत् हितम् इति भवति। किमर्थम् इति चेत् दधातेः हिः इति सूत्रेण तादौ किति हिः, धा इत्यस्य स्थाने हि इति आदेशः भवति। अतः हितम् इति रूपं भवति। प्रकृते वाक्ये एवम् उक्त्वा देवः अन्तर्धानः जातः इत्यस्मिन् वाक्ये क्तान्तं रूपमेव इष्टम्, अतः अन्तर्हितः इति प्रयोगः करणीयः। एवम् उक्त्वा देवः अन्तर्हितः जातः इति प्रयोगः करणीयः। यदि अन्तर्धान शब्द प्रयोगे एव प्रीतिः, न अहं कथमपि अन्तर्धान शब्दस्य प्रयोगमेव कर्तुम् इच्छामि, तस्मिन् शब्दे एव मम महती प्रीतिः अस्ति इति कश्चित् यदि वदति, तर्हि अन्तर्धान शब्दस्य प्रयोगं करोतु। अन्तर्धानं गतः इति प्रयोगः भवतु, तदापि न कोऽपि दोषः। अन्तर्धानः जातः इति न वक्तव्यम्, अन्तर्धानं गतः इति प्रयोगं करोतु इति ग्रन्थकारः मार्गान्तरं सूचयति। अग्रिमं वाक्यमस्ति, सः राजनीतिकक्षेत्रे पदं निधत्तवान्। निधत्तवान् इति अपशब्दः, निहितवान् इति प्रयोक्तव्यम्। कारणम् इदमिदानीं वयं ज्ञातवन्तः। धान्यधातोः क्तवतु प्रत्यये सति
दधातेः हि इति हि भवति। तदानीं नि इति उपसर्गः, हितवान् निहितवान् इति रूपम्। दत्तवान् इति रूपं तु असाधु एव। सः गृहतः बहिः गन्तुं पदानि अग्रे निहितवान् इति वक्तुं शक्यते। निहितवान्। अग्रिमं वाक्यं। सचिवः योजनां क्रियान्वेतुं प्रयत्नं कृतवान्। क्रियान्वेतुं प्रयत्नं कृतवान्। क्रियान्वेतुम् इति अपशब्दः। क्रियान्वितां कर्तुं, क्रियान्वेतुं न, क्रियान्वितां कर्तुम् इति, अथवा व्यवहारपथम् आनेतुम् इति वा प्रयोक्तव्यम्। काचित् योजना कृता अस्ति, तां योजनां क्रियान्वितां कर्तुम् इच्छति, अथवा तस्मिन्नेव अर्थे व्यवहारपथम् आनेतुम् इच्छति, तथा प्रयोक्तव्यम्। क्रियाशब्दः न उपसर्गः। क्रियान्वेतुम् इति किमर्थं न भवति इति चेत् क्रियाशब्दः न उपसर्गः। तस्मात् उपसर्गस्यैव धातौ अन्वयः नास्ति तस्य। अतः क्रियान्वेतुम् इति अपशब्दः। क्रियान्वितः, क्रियान्वयः इत्यादिषु क्रियाशब्देन समासः दृश्यते। यानी अन्वितशब्देन सह क्रियाशब्दस्य समासः अस्ति। क्रियान्वितः, क्रियान्वयः इत्यादिषु भवितुमर्हति। तस्मात् भ्रान्त्या क्रियान्वेति क्रियापदेन सह प्रयोगः कृतः अस्ति इति क्रियापदरूपस्य सत्तां चिन्तयन्ति केचन, किन्तु तथा न वक्तव्यम्। तर्हि योजनां क्रियान्वितां कर्तुम् अथवा योजनां व्यवहारपथम् आनेतुं सः प्रयतते, एवं वाक्यं वक्तव्यम्। अन्तिमम् एकं वाक्यम्, अस्मिन् सत्रे अन्तिमं वाक्यम्। रामः राक्षससंहाराय ब्रह्मास्त्रं प्रयुक्तवान् इति वक्तव्यमासीत्। किन्तु वक्ता कथं वदन् अस्ति इति चेत् ब्रह्मास्त्रं त्यक्तवान् इति प्रयुक्तवान् अस्ति। शुद्धं वाक्यमस्ति ब्रह्मास्त्रं प्रयुक्तवान् इति प्रयोगः उचितः। योद्धा धनुः गृहीत्वा बाणं प्रवर्तयति, एतदुच्यते बाणप्रयोगः इति। त्यागः तस्मात् अन्यः। महाभारतयुद्धे स्वजनान् दृष्ट्वा विषादं प्राप्य न योक्ष्ये इति उक्त्वा अर्जुनः धनुर्बाणादीन् भूमौ स्थापितवान्। सः उच्यते त्यागः। अहम् इतः परं धनुः गृहीत्वा युद्धं न करोमि इत्युक्त्वा धनुषः त्यागं कृतवान्। सः उच्यते त्यागः। एवं प्रयोग त्यागयोः अस्ति महान् अर्थभेदः। प्रकृतं तु रामः बाणं प्रयुक्तवान्, न तु त्यक्तवान्। अतः बाणं त्यक्तवान् इति प्रयोगः औचित्यं न आवहति। एतदपि मातृभाषा प्रभावकारणतः अस्माभिः क्रियते कदाचित् एवं वाक्यप्रयोगः। बाणं मुञ्चति इत्यपि बहुधा प्रयोगः कृतः दृश्यते प्राचीनैः। अतः बाणं मुञ्चति, बाणमोक्षं करोति तथा प्रयोक्तुं शक्यते, किन्तु बाणत्यागं करोति इति प्रयोगः न तथा उचितः। बाणप्रयोगः अथवा बाणमोक्षः इति वक्तुं शक्यते। बाणत्यागः इति प्रयोगः न तथा उचितः। एतावता अद्यतनं पाठं समापयामि। नमो नमः।